ओम श्री गुरुभ्यो नमः। संस्कृत साहित्ये पंचतंत्रादीनां लघुनीति कथानां वैशिष्ट्यं सरला भाषा सार्वकालिकाः संदेशाः च। अस्माकं संस्थायाः ज्येष्ठाः छात्राः नीति कथाः कथयन्ति। पश्यामः ताः कथाः किं बोधयन्ति। संस्कृत साहित्य में पंचतंत्र और ऐसी कथाओं की अपनी एक विशेषता है। ये सरल भाषा में है और ये शाश्वत संदेश देते हैं। हमारे संस्था के कुछ ज्येष्ठ छात्र आज कुछ कथाएं सुनाएंगे। ये कथाएं हमें क्या सीख देती है, आइए देखते हैं इस अगले कार्यक्रम में। नमो नमः। अहम पंचतंत्रतः एकां कथां वदामि। सिंहः मूषकः च इति। एकस्मिन् वने एकः सिंहः वसति। एकदा सः निद्रां करोति। तत्र केचन मूषकाः क्रीडन्ति। तेषु एकः मूषकः कुतूहलेन सिंहस्य समीपे आगच्छति। किञ्चित् कालादनन्तरं सः मूषकः सिंहस्य उपरि आरोहति, क्रीडति च। मूषकस्य सा क्रीडा सिंहम् उत्थापयति। मूषकं दृष्ट्वा सः कोपितः भवति। मूषकः बहु बिभेति। सः सिंहं वदति, हे वनराज, क्षम्यताम्, कृपया मां मा मारयतु। अहं कदाचित् भवतः साहाय्यं करिष्यामि। सिंहः तं मूषकं न मारयति। तदनन्तरम् एकस्मिन् दिने सः सिंहः आखेटकस्य जाले बद्धः भवति। मूषकः तत् पश्यति। सः झटिति जालस्य कर्तनं कृत्वा सिंहं मुक्तं करोति। मूषकस्य सिंहस्य च मित्रता भवति। तात्पर्यं संकटकाले उपकारं करोति सः एव मित्रं। जीवने सन्मित्रं अमूल्यम्। धन्यवादः। नमस्कारः। एषा कथा अम्लानि द्राक्षाफलानि। एकदा एकः शृगालः बहु क्षुधितः। सः वने अत्र तत्र सर्वत्र अटति, परन्तु भोजनं न प्राप्नोति। अन्ते सः वनस्य समीपस्थं एकं ग्रामे प्रतिगच्छति। तत्र बहून द्राक्षाफलान् गुच्छान् पश्यति। सः बहु आनन्दितः भवति। सः चिन्तयति, अहो किं भाग्य मम, इदानीं रुचिराणि एतानि द्राक्षाफलानि खादामि, तदनन्तर सम्यक निद्रां करोमि। ते अपि सर्वे गुच्छाः उच्चस्थाने सन्ति। अन्ते तान् प्राप्तुं सः दंफं करोति। एकवारं, द्विवारं, त्रिवारं, बहुवार प्रयत्नं करोति, परन्तु गुच्छान् स्पर्शम् अपि कर्तुं न शक्नोति। अन्ते सः बहु शान्तः भवति। सः वदति, एतानि द्राक्षाफलानि अम्लानि सन्ति, मम
तु न अवश्यकामि, अन्यत्र एव गच्छामि। सः एवम् उक्त्वा ततः निर्गच्छति। तर्हि कथायाः तात्पर्यं किम्? यत् प्राप्तुं न शक्नोति तस्य निन्दाकरण इति मनुष्यस्य स्वभावः प्रायः। सत्यं खलु? धन्यवादः। नमो नमः। मम कथा बुद्धिमान शिष्यः। काशीनगरे एक पण्डितः वसति। पण्डित समीपं एक शिष्यः आगच्छति। शिष्यो वदति, आचार्य, विद्याभ्यासार्थम् अहम् आगतः। बुद्धिपरीक्षार्थं पण्डित आचार्य पृच्छति, वत्स, देवः कुत्र अस्ति? शिष्यो वदति, देवः कुत्र नास्ति, भवान् एव वदतु। संतुष्ट गुरु वदति, देवः सर्वत्र अस्ति, देवः सर्वव्यापी, त्वं बुद्धिमान्, विद्याभ्यासार्थं त्वं अत्र एव वस। देवः तु सर्वत्र अस्ति। स शिष्यः बुद्धिमान् किल? आकाशात् पतितं तोयं यथा गच्छति सागरं, सर्वदेव नमस्कारं केशवं प्रति गच्छति। नमो नमः। धन्यवादः।